अथ नवमोऽध्यायः नारद उवाच एवं सुरादयः सर्वे ब्रह्मरुद्रपुरःसराः नोपैतुमशकन्मन्यु संरम्भं सुदुरासदम् साक्षाच्छ्रीः प्रेषिता देवैर्दृष्ट्वा तन्महदद्भुतम् अदृष्टाश्रुतपूर्वत्वात् सा नोपेयाय शङ्किता प्रह्लादम् प्रेषयामास ब्रह्मावस्थितमन्तिके तातः प्रशमयोपेहि स्वपित्रे कुपितम् प्रभुम् तथेति शनकैराजन् महाभागवतोर्भगः उपेत्य भुवि कायेन न नाम विधिताञ्जलिः स्वपादमूले पतितम् तमर्भगम् विलोक्य देवः कृपया परिप्लुतः उत्थाप्य तच्छीर्ष्ण्य दधात् कराम्बुजम् काला हि वित्रस्तधियाम् कृताभयम् स तत्करस्पर्शधुताखिलाशुभः सपद्यभिव्यक्तपरात्मदर्शनः तत्पादपद्मम् हृदि निर्वृतो दधौ हृष्यत्तनुः क्लिन्नहृदश्रुलोचनः अस्तौ शीद्धरिमेकाग्र मनसा सुसमाहितः प्रेमगद्गदया वाच तन्यस्तहृदये क्षणः प्रह्लादौ वाच ब्रह्मादयः सुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसाम् प्रवाहैः नराधितुम् पुरुगुणैरधुनापि पिप्रुः किम् तोष्टुमर्हति स मे हरिरुग्रजातेः मन्ये धनाभिजनरूपतपः श्रुतौ जास्तेजः प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तु तोष भगवान् गजयूथपाय विप्राद्विषड्गुणयुतादरविन्दनाभ पादारविन्दविमुखांश्वपचम्बरिष्ठम् मन्येतदर्पितमनोवचने हितार्थ प्राणम् पुनाति सकुलम् न तु भूरिमानः नैवात्मनः प्रभुरयम् निजलाभपूर्णो मानम् जनादविदुषः करुणो वृणीते यत्यज्जनो भगवते विदधीतमानम् तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तस्मादहम् विगतविक्लव ईश्वरस्य सर्वात्मना महि गृणामि यथा मनीषम् नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन सर्वैहमीभिधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्भिजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितम् भगवतो रुचिरावतारैः तद्यच्छमन्युमसुरश्च हतस्त्वयाद्य
मोदेत साधुरपि वृश्चिक सर्पहत्या लोकाश्च निर्वृतिमिताः प्रतियन्ति सर्वे रूपं नृसिंह विभवाय जनाः स्मरन्ति नाहं विभेम्यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रात् आन्त्रस्रजः क्षतजकेशरशङ्कुकर्णा निर्हादभीतदिगिभादरिभिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्र संसारचक्रकदनाद् ग्रसतां प्रणीतः बद्धः स्वकर्मभिरुषुत्तमतेऽङ्घ्रिमूलम् प्रीतोपवर्गशरणम् वयसे कदा नु यस्मात् प्रियाप्रियवियोगसयोगजन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहम् ब्रूमन् भ्रमामि वद मे तव दास्य योगम् सोऽहं प्रियस्य सुहृदः परदेवताय लीलाकथास्तव नृसिंहविरिञ्च गीताः अञ्जस्तितर्म्यनुगुणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गः बालस्य नेह शरणं पितरौ नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नौः तप्तस्य तत्प्रतिविधिर्य इहाञ्जसेष्ट स्तावद्विभो तनुभृताम् त्वदुपेक्षितानाम् यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुतयस्त्वपरः परो भावः करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलं भवतः स्वरूपम् मायामनः सृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यदजयार्पितषोडशारं संसारचक्रमजकोतितरे त्वदन्यः सत्त्वं हि नित्यविजितात्मगुणः स्वधाम्ना कालो वशीकृत विसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वर षोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् दृष्टा मयादिवि विभोऽखिलधिष्ण्यपाना मायुः श्रियो विभव इच्छति याञ्जनोऽयम् यैस्मत्पितुः कुपितहासबिजृम्भितभ्रु विस्फूर्जितेन लुलिताः स तु ते निरस्तः तस्मादमूस्तनुभृता महमाशिषोऽज्ञ आयुः श्रियं विभवमैन्द्रियमाभिरिञ्चात् नेच्छामि ते विलुलितानुरुविक्रमेण कालात्मनोपनय मां निजभृत्यपार्श्वम् कुत्राशिषः श्रुतिसुखा मृगतृष्णिरूपाः
क्वेदं कलेवरमशेषरुजां विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवैः शमयन्दुरापैः क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्वतवानुकम्प न ब्रह्मणो न तु भवज्यन वैरमाया यन्मेऽर्पितः शिरसि पद्मकरः प्रसादः नैषा परावरमतिर्भवतो ननु स्याज्जन्तोर्यथात्मसुहृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुयः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथं न विसृज तव भित्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्वधश्च मन्ये स्वभृत्यऋषिवाक्यमृतं विधातुम् खड्गं प्रगृह्य यदवोचद सद्विधित्सु स्त्वामीश्वरो मदपरो वतुकं हरामि एकस्त्वमेव जगदेतदमुष्ययत्वा माद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्थ यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषेत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनिपीतनिद्रा स्तुर्ये स्थितो न तु तमो न गुणांश्च युङ्क्षे तस्यैव ते वपुरिदं निजकालशक्त्या सञ्चोदितप्रकृतिधर्मण आत्मगूढम् अम्भस्य अनन्तशयनाद्विरमत्समाधेर्नाभेरभूत् स्वकणिका बटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमान स्त्वां बीजमात्मनिततं स्वबहिर्विचिन्त्य नाविन्ददब्दशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमुहोपलभेत बीजम् सत्त्वात्मयो निरतिविस्मित आस्थितोऽब्जम् कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवातिसूक्ष्मम् भूतेन्द्रियाशयमये विततं ददर्शो एवं सहस्रवदनाङ्घ्रिशिरः करोरु नासास्य कर्णनयनाभरणायुधाढ्यम्
मायामयं सदुपलक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्चः तस्मै भवान् हयशिरस्तनुभं च बिभ्रद् वेदद्रुहावतिवलौ मधुकैटभाख्यौ हत्वा नयच्छ्रुतिगणांस्तु रजस्तमश्च सत्वं तव प्रियतमां तनुमामनन्ति इत्थं द्वितीयगृषितेवझषावतारैर्लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपासि युगानुवृत्तं छन्नः कलौ यदभव स्त्रियुगोऽथ सत्त्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधुतीव्रम् कामातुरं हर्षशोकभयैषणार्दं तस्मिन् कथं तव गतिं विमृशामि दीनः जिह्वैकतोच्युत विकर्षति माभितृप्ता शिश्नोऽन्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्चपलदृक् क्व च कर्मशक्तिर्बह्व्यः सपत्न्य इव गेहपतिं लुनन्ति एवं स्वकर्मपतितं भववैतरण्या मन्योऽन्यजन्ममरणाशनभीतभीतम् पश्यञ्जनं स्वपरविग्रहवैरमैत्रं हन्तेति पारचरपीप्रिहि मूढमद्य कोऽन्वत्र तेऽखिल गुरो भगवन् प्रयास उत्तारणेऽस्य भवसंभवलोपहेतोः मूढेषु वै महदनुग्रह आर्तवन्दो किं तेन ते प्रियजना ननु सेवतां नः नैवोद्विजे परदुरत्ययवैतरण्या स्त्वद्वीर्यगाय नमः मृतमग्नचित्तः शोचेततो विमुखचेतस इन्द्रियार्थ मायासुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षये को नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये यन्मैथुनादिगृहमेधि सुखं हि तुच्छम् कण्डूयनेन करयोरिव दुःखदुःखम् तृप्यन्ति नेह कृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजं विषहेतधीरः मौनव्रतश्रुततपोऽध्ययनस्वधर्म व्याख्यारहो जपसमाधय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत न वात्र तु दाम्भिकानां रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविवन चान्यदरूपकस्य
युक्ताः समक्षमुभयत्र विचिन्वते त्वाम् योगेन बह्निमिव दारुषु नान्यतः स्यात् त्वं वायुरग्नि रवनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्त्वदस्त्यपि मनोवचसा निरुक्तम् नैते गुणानगुणिनो महदादयो ये सर्वे मनः प्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हित्वा मेवं विमृश्य सुधियो विरमन्ति शब्दात् तत्ते अर्हत्तम नमः स्तुतिकर्म पूजाः कर्म स्मृतिश्चरणयोः श्रवणं कथायाम् संसेवया त्वयि विनेति षडङ्गया किम् भक्तिम् जनः परमहंसगतौ लभेतो नारदो उवाच एतावद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादम् प्रणतम् प्रीतो यतमन्युरभाषत श्रीभगवानुवाच प्रह्लाद भद्र भद्रं ते प्रीतोऽहं ते सुरोत्तम वरं वृणीष्वाभिमतं कामपूरोऽस्म्यहं नृणाम् मामप्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तु रात्मानं तप्तुमर्हति प्रीणन्ति ह्यत मां धीराः सर्वभावेन साधवः श्रेयस्कामा महाभागाः सर्वाशामाशिषां पतिम् एवं प्रलोभ्यमानोऽपि वरैर्लोकप्रलोभनैः एकान्तित्वाद् भगवति नैच्छत्तानसुरोत्तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते भगवत्स्तवो नाम नवमोऽध्यायः।